उदुत्यञ्जातवेदसम् देवम् वहन्ति केतवाः दृशे विश्वाय सूर्यम् अपत्येतायवो यथा नक्षत्रायन्त्यक्तुभिः सूराय विश्वचक्षसे अदृश्रमस्य केतवो विरश्मयोजनाम् अनु भ्राजन्तो अग्नयो यथा तरणिर्विश्वदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनम् प्रत्यङ्गेवानाम् विशः प्रत्यङ्गुदेशि मानुषान् प्रत्यङ्विश्वम् स्वर्दृशे येनापावकचक्षसा भुरण्यन्तम् जनाम् अनु त्वम् वरुण पश्यसि विद्या मे शिरजस्पृथ्वः विमानो अक्तुभिः पश्यञ्जन्मानि सूर्य सप्तत्वा हरितो रथे वहन्ति देवसूर्य शोचिष्टे संविचक्षण अयुक्त सप्त शुन्ध्युवः सूरो रथस्य नप्त्याः